ओंकारोबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कन्ध सप्तमोऽध्यायः दक्षयज्ञसमापनम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकः। मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यता अभ्यध्यायी महाबाहो प्रहस्य श्रूयतामिति। श्रीमहादेव उवाच नाघं प्रदेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया। प्रजापतेर्दग्धशीर्णो भवत्वजं मुखं शिरः मित्रस्य चक्षुषेख्येत भागं स्वं बर्हिषो भवः। पूषा तु यजमानस्य दद्भिर्जक्षतु पृष्ठभुक् देवा प्रकृतसर्वाङ्गा जेम उच्छेषणं ददुः। बाहुभ्यामश्विनोः पुष्णो हस्ताभ्यां कृतबाहव भवन्तोऽध्यर्य पश्चान्ये वस्तस्प्रस्तुर्भृगुर्भवेत्। मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीढुष्टमोदितं परितुष्टात्मभिस्तात साधु साध्वीत्यथा ब्रुवन्। ततो मीढ्वा समामन्त्र्य सुनासीरा सहर्षिभिः
भूयस्तद्देव जजनं समिढ्रत् वेदसो जजुः विधाय कार्त्स्येन च ददाह भगवान् भव सन्दद्धु कस्य कायेन शवनीय पशुः शिरः सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोत्तस्थो ददृशे चाग्रतो मृडम् तदा वृषध्वजद्वेष कलिलात्मा प्रजापति शिवावलोकदव भवद्भद्र इमामल भवस्तवाय कृताधि नाशक्नोदनुरागतः उत्कण्ठ्यात् बाष्पकलया सम्परेतां सुतां स्मरन् कृच्छ्रात्रसंभव च मनः प्रेम विह्वलितः सुधी सशंस निर्व्यलीकेन भावेनेशं प्रजापतिः दक्ष उवाच भूयाननुग्रहो भवता कृतो मे दण्डस्त्वया मयि वृतो यदपि प्रलब्ध न ब्रह्मबन्धुषु च वां भगवनवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्यातपोव्रतधरान् मुखतस्म विप्रान् ब्रह्मात्म तत्त्वमवितुं प्रथमं त्वमस्रात् तद्ब्राह्मणान् परमसर्वविपत्सुपासि पालः पशुनिव विभो प्रगृहीतदण्डः जो असौ मया विजित तत्तदृशा स्वायं क्षिप्तो दुरुक्तिविषखैर्गणज्यतन्माम् अर्भान् पतन्तं महर्तं मुनिन्द्यापात् दृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत् मैत्रेय उवाच क्षमापैवं समिध्वंसं ब्रह्मणा चानुमन्त्रितः कर्म सन्तानयामास सोपाध्याय त्वरिगादिभिः वैष्णवं यज्ञसन्तते त्रिकपालं द्विजोत्तमा पुरोडासं निरवपन् वीरसंसर्गशुद्धये अध्यर्युणाक्तविहविषा यजमानो विशाम्पते धिया विशुद्धया दद्दौ तथा प्रादुरभूद्हरिः तदा स्वप्रभया तेषां द्योतन्त्यन्ता दिशो दश मुष्णं तेज उपानीत स्तार्खेण स्तोत्रवाजिना श्यामो हिरण्यरसनो अर्ककिरीटजुष्टो नीलाळकभ्रमरमण्डितकुण्डलाश्च कम्बुब्जचक्रशरचापगदासि चर्म व्यग्रैर्हरणिहिरण्मय भुजरैव कर्णिकारः वक्षस्यधीश्रितभवधूर्वनमाल्यदार हासावलोककलया रमयंश्च विश्वं पार्श्वभ्रमद्व्यजनचामरराजहंस श्वेतातपत्रशशिनो परिरज्यमानः तमुपागतमालक्ष्य सर्वे सुरगुणादय प्रणेमु सहसोत्थाय ब्रह्मेन्द्रत्रक्षनायकाः तत्तेजसा हतरुच सन्नजिह्वाससाध्वसा मूर्ध्ना धृताञ्जलिपुटा उपतस्तुरुधोक्षयम् अप्यर्वागृत्तयोजस्य महित्वात्मभुवादय यथामति गृह्णन्ति स्म कृतानुग्रहविग्रहम् दक्षो गृहीतार्हणसाधनोत्तमं यज्ञेश्वरं विश्वसृजां परं गुरुं सुनन्दनन्दाद्यनुगैर्वृतं मुदा गृणन् प्रपेदे प्रजतः कृताञ्जलिः दक्ष उवाच शुद्धं स्वधाम्नो परताखिलबुद्ध्यभस्तं चिन्मात्रमेकमभयं प्रतिषिध्यमायां तिष्ठं स्तयैव पुरुषत्वम् उपेत्य तस्याम् आस्ते भवान् परिशुद्ध इवात्मतन्त्रः ऋत्विजौचुः
तत्त्वं न ते वयं मनञ्जनरुद्रशापात् कर्मण्यवग्रह धियो भगवन् विदाम धर्मोपलक्षणमिदं त्रिवृद्धधराख्यं ज्ञातं यदर्थमधिदैव मदो व्यवस्था सदस्याऊचुः उत्पत्त्यद्वन्नशरणः कुरुक्लेशदुर्गेन्तकोग्रव्यालान्विष्टे विषयं मृगतृष्यात्मगेहोरुभारः द्वन्द्वस्वभ्रे खळ मृगभये शोकदावेज्ञसार्थ पादौ कस्ते शरणद कदा जाति कामोपसृष्ट रुद्र उवाच तव वरदवराङ्घ्रा वासिसेहाखिलार्थे ह्यपि मुनिभिः शक्तैरादरेणार्हणीये यदि रचितधियं मा विद्यालोकपविद्धं जपति न गणये तत्त्वत्परानुग्रहेण भृगुरुवाच जन्मायया गहनयापहृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसे शपन्तः नात्मनस्थितं तव विद्यन्तधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः ब्रह्मोवाच नैतत्स्वरूपं भवतसौ पदार्थ भेदग्रहे पुरुषो यावदिक्येत् ज्ञानस्य चार्थस्य गुणस्य चाश्रयो मायामयाद्व्यतिरिक्तो ततस्त्वम् इन्द्र उवाच इदमप्यच्युत विश्वभावनं वपुरानन्दकरं मनोदृशाम् सुरविद्युत्क्षपणैर्दायुधैर्भुजदण्डैरुपपन्नमस्तभिः पत्न्योवाच यज्ञोऽयं तव यजमानायकेन सृष्टो विध्वस्तपशुपतेनाद्यदक्षकोपात् तं नष्टं शवशयना वसान्तमेधं यज्ञत्पुण्डलिरुचा जुषा पुनीः ऋषयौजुः अनन्वितं ते भगवन् विचेष्टितं यदात्मना तरसिः कर्मं राज्यसे विभूतये जत उपसेदुरीश्वरीं न मन्यते स्वयम् अनुवर्तितिं भवान् सिद्धाऊचुः अयं त्वत्कथामृष्टपीयूषनद्यां मनोवारुणः क्लेशः दावाग्निदग्धः तृषार्तो अवगाढो न संस्मारदावं न निष्क्रामति ब्रह्म सम्पन्नवन्नः यजमान्युवाच स्वागतं ते प्रसीदेश तुभ्यं नमः श्रीनिवास श्रिया कान्ताय त्राहिणः त्वामृतेधीश नाङ्गैर्मखशोभते शीर्षहीन कबन्धो यथा पुरुषः लोकपालावचुः दृष्टः किं नो दृग्भीरसद्ग्रहैस्त्वं प्रत्यग्दृष्टा दृश्यते येन दृश्यं माया ह्येषा भवदेया हि भूमन् जस्तं षष्ठपञ्चभिर्भासीभूतैः योगेश्वरावचुः प्रेयन्यत्यन्यस्तं मुतस्त्वयि प्रभो विस्मात्मनिख्यन्न पृथग्जात्मनः अथापि भक्ते सतयोपधावता मनन्यवृत्त्यानुगृहाण वत्सलः जगदुद्भवस्थितिलहेषु दैवतो बहुभिद्यमानः गुणयात्ममायया रचितात्मभेदमतये स्वसंस्थया विनिर्वर्तित भ्रमगुणात्मने नमः ब्रह्मोवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च सूतये निर्गुणाय च तत्काष्ठां नाहं वेद परेऽपि च अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं बहेष्वध्वराज्यसिक्तं तं यज्ञं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञं देवाऊचुः पुरा कल्पापयस्वकृत् मुदरीकृत्य विकृतं त्वमेवाद्यस्तस्मिन्
सलिल उरोगेन्द्राधिशयने पुमान् शेषे सिद्धैर्हृदि बिमृषीताध्यात्मपदवी सो एवाद्याख्योर्जः पथि चरसीभूत्या नवसिनः गन्धर्वाचुः अंशास्ते देवमरीचयादयते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगा क्रीडाभाण्डं विश्वमिदं जस्य विभुमन् तस्मै नित्यं नाथ नमस्ते करवाम विद्याधरावचुः त्वन्माययार्थम् अभिपद्य कळेबरस्मिन् कृत्वा ममाहमिति दुर्मतेरुत्पत्त्यै स्वै क्षिप्तोऽप्यसत् विषयलालसात्ममोहं जुष्मत्कथामृतनिषेवक उद्बुध्यसेत् ब्रह्मणावचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्रसमिद्धर्भपात्राणि च त्वं सदस्य द्विजो दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः त्वं पुरागां रसायामः सुकरो दंष्ट्रया पद्मिनीं वारुणेन्द्रो यथा स्तूयमानो नन्दलीलया योगिभिर्युज्यहर्थत्रयी गात्रयज्ञकर्तुः स प्रसीद त्वमस्माकम् आकाङ्क्षतां दर्शनं ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञसेते यज्ञविघ्नाख्यं जानति तस्मै नमः मैत्रेय उवाच इति दक्ष कविर्यज्ञं भद्ररुद्रावमर्षितं कीर्त्यमाने हृषिकेशे सन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभासाभास्य प्रीयमाण इवानग श्रीभगवानुवाच अहं ब्रह्मा च सर्वस्य जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृग्विशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दध्रे संज्ञां क्रियोचिताम् तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि भेदेनाज्ञोऽनुपश्यति यथा पुमान्न स्वाङ्गेषु शिरः प्राण्ये दिशु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणामेकभावानां जो नो पश्यति वैभिधां सर्वभूतात्मनां ब्रह्मन् स्वशान्तिं नधिगच्छति मैत्रेय उवाच एवं भगवतादिष्टः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवानुभयतो ददत् रुद्रं तस्वेन भागेन ह्युपाधावत्समाहितः कर्मणोदबवासस्थानेन सोमपानीतरानपि उदभस्य सहर्षिभिः सस्नावभृतं ततः रुद्रं तस्वेन भागेन ह्युपाधावत्समाहितः कर्मणोदवसानेन सोमपानीतरानपि उदभस्य सहत्विर्घिगभिः सस्नावभृतं ततः तस्माऽप्यनुभावेन स्वेनैवाप्तराधसे धर्म एव मतिं दत्त्वा श्रीदशास्ते दिवं जजुः एवं दाक्षायणी हित्वा सती पूर्वकळेबरं यज्ञे हिमवतः क्षेत्रे मेनयामिति शुश्रुवम् तमेव दयितं भूय आवृङ्क्ते पतिमम्बिका अनन्यभावैकगतिं शक्तिः सुप्तेव पुरुषम् एतत् भगवतः शम्भो कर्मदक्षादरद्र श्रुतं भागवतात् शिष्यात् उद्धवान्ने बृहस्पतेः इदं पवित्रं परमेशचेष्टितं
जशस्यादशस्यमायुषम् अघौघवर्षणं जो नित्यदा कर्ण्य नरो निकीर्तयेत् धूनोत्यघं कौरवभक्तिभावता। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञसमापनं दक्षयज्ञसन्धानं नाम सप्तमोऽध्यायः। भीमस्यापि ऋणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं वशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।